सौम्या भगिनी श्रूयते वा? Yes, sir, I am able to hear. यस्य ज्ञानदया सिन्धो रगाधस्य नघा गुणाः सेव्यतामक्षयो धीरा सर्षिये चामृताय च अथवा वारिवर्गः। वारिवर्गस्य किञ्चिदिव पुनरावर्तनं कृत्वा अभ्यासान् प्रति गच्छामः। सौम्या भगिनी भवत्या वक्तुं शक्यते वा? ओके सर। समुद्रोऽभिरकूपारः पारावारः सरित्पतिः उदन्वानुदधिः सिन्धुः सरस्वान् सागरोर्णवः रत्नाकरो जलनिधिर्यादः पतिरपां पतिः तस्य प्रभेदाः क्षीरोदो लवणोदस्तथा परे आपस्त्री भूम्निवार्वारि सलिलं कमलं जलं पयः कीलालममृतं जीवनं भुवनौ वनं कबन्धमुदकं पाथः पुष्करं सर्वतोमुखम् अम्भोर्णस्तोयपानीयनीरक्षीराम्बुशम्बरम् Kshirombushambaram is also right, sir. Kshirambusambaram is better. Kripitam kandamastri syad जीवनीयं कुशं विषं मेघ पुष्पं धनरसस्त्रिषु द्वे आप्यमं मयम् भंगस्तरंग ऊर्मिर्वा स्त्रियां वीतिरथोर्मिषु महत्सूलोलकल्लोलौ स्यादावर्तोऽम्भसां भ्रमः पृशन्ति बिन्दु पृशताः पुमांसो विपृशस्त्रियां चक्राणि पुटभेदास्युर्भ्रमाश्च जलनिर्गमाः कूलं रोधश्च तीरञ्च प्रतीरञ्च तटन्त्रिषु पारावारे परार्वाचि तीरे पात्रं तदन्तरम् द्वीपोस्त्रियामन्तरीपं यदन्तर्वारिणस्तटम् तोयोत्थितं तत्पुलिनं सैकतं सिकतामयम् निषद्वरस्तु जम्बालः पङ्को स्त्रीशादकर्दमौ जलोच्छ्वासाः पारिवाहः कूपकास्तु ज्वलोच्छ्वासाः परिवाहाः कूपकास्तु विदारकाः नाव्यन्त्रिलिङ्गं नौतार्ये स्त्रियां नौस्तरणिस्तरिः उडुपन्तु प्रवः कोलस्त्रोतोऽम्बुसरणं स्वतः आतरस्तरपण्यं स्याद्द्रोणी काष्ठाम्बुवाहिनी सायात्रिकः कोतवणिः कर्णधारस्तु नाविकः नियामकाः कोतवाः कूपको गुणवृक्षकः नौकादण्डः क्षेपणी स्यादरित्रङ्के निपातकः अभ्रिस्त्रीकाष्ठकूद्दालः सेकपात्रं तु सेचनम् यानपात्रं तु पोतोऽब्धि भवेत् त्रिषु समुद्रियम् क्लीबेर्धनावन्नावोर्धे तीतनौकेति नुत्रिषु विश्वागाधात् प्रसन्नोच्छ कलुषोन्नच्छ आविलः निम्नं गभीरमुत्तानन्तद्विपर्यये अगाधमतलस्पर्शे कैवर्ते दाशधीवरौ आनायः पुंसि जालं स्यात् क्षणसूत्रं पवित्रकम्
मत्स्याधानी कुवेणी स्यात् बडिशं मत्स्यवेधनम् पृथुरो मार्जशो मत्स्यो मीनो वैसारिणोऽण्डजः शकलीचाथ गडकः शकुलार्भकः सारशकलीचाथ गडकः शकुलार्भकः सहस्रदंष्ट्रः पाठीन उलुपी शिशुकः समौ उलूपी सहस्रदंष्ट्रः पाठीन उलूपी शिशुकः समौ नलमीनश्चिलिचिमः प्रोष्ठीतुषफरीद्वयोः क्षुद्राण्डमत्स्य सङ्घातः पोताधानमथोजशाः रोहितो मद्गुरः शालो राजीवः शकुलस्तिमिः तिमिङ्गिलादयश्चाथा यादांसि जलदन्तवः तद्भेदाशिशुमारोत्र शङ्खवो मकरादयः स्यात् कुलीरः कर्कटः कूर्मे कमठकच्छपौ ग्राहो वहारो नक्रस्तु कुम्भीरोऽथ महीलता गण्डूपदः किञ्चुलको निहाका गोधिका समे रक्तपातु जलौकायां स्त्रियां भूमिजलौकसः मुक्तास्फोटा स्त्रियां शुक्तिः शङ्खः स्यात् अम्बुरस्त्रियौ क्षुद्रशङ्खाः शङ्खनखा शम्बूकाजलशुक्तयः भेके वर्षाभूषालूरप्तवदर्दुराः शिलीगण्डूपदी भेकी वर्षाभ्वीकमठीडुलिः मद्गुरस्य प्रिया शृङ्गीदुर्नामा दीर्घकोशिका जलाशया जलाधारस्तत्रागाधजलौ ह्रदः आहा वस्तुनिपानं स्यादुपकूपजलाशये पुंस्येवान्धुः प्रहीकूप उदपानन्तु पुंसि वा नेमिस्त्रिकास्य वीणाहो मुखबन्धनमत्स्य यत् पुष्करिण्यान्तु खातं स्यादखातं देवखातकम् पद्माकरस्तडागोस्त्रीकासारः सरसीसरः देशन्तः पल्वलञ्चाल्पसरो वापीतु दीर्घिका हेयन्तु परिखाधारस्त्वम्भसां यत्र धारणम् स्यादालवालमावालमावापोथ नदी सरित् तरङ्गिनी शैवलिनी तटिनी ह्रादिनी धुनी स्रोतस्वती द्वीपवती स्रवन्ती निम्नगापगा कूलङ्कषा निर्झरिणी रोधा वक्त्रा सरस्वती गङ्गा विष्णुपदी जह्नुतनया सुरनिम्नगा भागीरथी त्रिपथगा त्रिस्रोता भीष्मसूरपि कालिन्दी सूर्यतनया यमुना शमनस्वसा देवा तु नर्मदा सोमोद्भवा मेकलकन्यका करतोया सदा नीरा बाहुदा सैतवाहिनी शतदृस्तु शुतुभ्रिस्याद्विपाशस्तु विपाट् स्त्रियाम् शोणो हिरण्यवाहः स्यात् कुल्याल्पा कृत्रिमा सरित् शरावती वेत्रवती चन्द्रभागा सरस्वती गोदावरी भीमरथी कृष्णवेणी च गौतमी
कावेरी सरितोऽन्याश्च सम्भेदः सिन्धुसङ्गमः द्वयो प्रणाली पयसः पदव्यान्त्रिषु तूत्तरौ देविकायां सरव्यां च भवेदाविकसारवौ सौगन्धिकं तु कल्हारं हल्लकं रक्तसन्ध्यकं स्यादुत्पलं कुवलयम् अथ नीलाम्बुजन्मथ इन्दीवरं च नीलेऽस्मिन् सिते कुमुदकैरवे शालूकमेशं कन्दस्याद्वारिपर्णी तु कुम्भिका जलानीली तु शैवालं शैवालोऽथ कुमुद्वती कुमुदिन्यां नलिन्यां तु बिसिनी पद्मिनी मुखाः पापुंसि पद्मनलिनमरविन्दं महोत्पलं सहस्रपत्रं कमलं शतपत्रं कुशोषयम् कुशेषयम् कुशेषयम् सहस्रपत्रं कमलं शतपत्रं कुशेषयम् अङ्केरुहन्तामरसं सारसं सरसीरुहम् विसप्रसूनराजीव पुष्कराम्भोरुहाणि च पुण्डरीकं सिताम्भोजमथ रक्तसरोरुहे रक्तोत्पलं कोकनदं नालो नालमथा स्त्रियां मृणालं विषमभ्यादिपदं षण्डमस्त्रियां करहाटशिफाकन्दः किञ्जल्कः केसरोस्त्रियां संवर्तिका नवदलं बीजकोशो वराटकः इति वारिवर्गः। उत्तमं, वेरि गुड्। इदानीम् अभ्यासं प्रति गच्छामः। धन्यवादाः। Before I go to another screen, I just wanted to show you something. Let us go to our Sanskrit from home. So if you go to the Amarakosha web page, the course page, see we have almost given all the Varga wise assignments. So if you see here, Svarga Varga, Vyomadik, second assignment, third assignment, Kala Varga, we have to discuss this. Then you have Dhi Varga discussed, Vak Shabda discussed, Natya discussed, and Patala Bhogi Naraka discussed, Vari Varga we are currently discussing. Then audio we have Svarga Varga audio, Dig Varga audio, separate audios for memorization. So people who have joined late for the class can listen to this audio, and this audio will be according to the text in the website which Vyoma has developed, and let us follow that audio, this audio. So you have audio up to Natya Varga. There are few audios that are yet to come, which is I think we have Shabdadi Varga, Patala Bhogi Varga, Naraka Varga, and Vari Varga. Audio is yet to come, but it will come in next few days. But you can start practicing this. So we will be having, once we finish the exercises, we will close the class. We will see what are the doubts that are present in the minds of the this one, and then we will conduct the test. So for the test, again, this will be a Prathama Kanda test, written test, which consists of Linga, Vibhakti, and the Padacheda only. Sandhi, Samasa, all those complex questions will not be there. Then that written test will be a multiple choice test. That is an optional test. People who are not by-hearted, they can take the written test, or people who are by-hearted also can take the written test. Now there will be a memorizer test where
there are some children like Narayana, Sukriti, Daksha, Geetika, and lot of people who are there who are willing to take the memorization test. Whatever adhyayas, whatever kandas they are ready, they can take the test. So they can indicate in the registration form which are the vargas they are trying to memorize. They will be able to memorize. So there will be a memorization test. Then there will be a Parayanam test, which is all the entire Prathama Kanda put together. So you will not have one Parayanam test for Sarga, one Parayanam test for Digvarga, like that. Parayanam means anywhere you should be able to do Parayanam in the entire Prathama Kanda. All these things we will be finishing by the end of November. So after that we will take a break and then start the Dvitiya Kanda. So this is the plan for the course, Amara Kosha Prathama Kanda course. Then we also, I will give you some other, the practice paper for the written test will be similar to the exercises, the exercise document which is here. So any doubts you can write to me, we can ask the question. I will definitely answer. But for today we will do some more exercises and then we will go forward. So I think we finished, how many mains we finished? Anybody remembers? Soumya Bhagini, do you remember how many mains we finished? Sir, I think we were in page 3 or 2. We were first 2 mains. I think we did, sir. Okay, you are right. First 2 mains. So we'll go for the third main. Now the third main is Padamidam Kasya Vachakam. Oh, this is the answer sheet. Okay. I should have opened the question. Padamidam Kasya Vachakam. So what does this word represent? So people who want to answer can lift their hand. You can raise their hand. Sushila Subramaniam. Yes. Reva ityukte kim Bhagini? Sushila Bhagini? Reva ityukte Narmada Nadi. Narmada Nadi. Uttamam. So it even in Srimad Bhagavatam it comes. Reva. Kalindi. Everybody knows. Yamuna. Kairavam. Kairavan. Kumudam. Shvetakamanthal. Pool. Very good. Very good. Very good. Bisini. Bisini is Nalini Kamal ka Samu. I mean the group of Kamal. Nalini, Padmini, Kamalini. Correct. Group of lotus. Group of, yes, group of. Kruthuroman, Matsyaha. Matsyaha. Okay, very good. Next, you want to continue? I can. Like yeah. Fourth one. Sekapatram Susechanam. Okay. Yadamsi Jalajantavaha. Yadamsi Jalajantavaha. Very good. Samvartika Navadalam. Very good. Itya Marasimha Krutau Namalinganu Shasane. Bija Kosho Varatakaha. Bija Kesho or Kosho? I just checked it. Kosho. Kosho. Bija Kosho Varatakaha. Very good. Dhanyavadaha. Sushila Bhagini, Dhanyavadaha. Dhanyavad. Sukriti. Padmam. Padmam. Paryaya Padam. Vapumsi. Padmam Nalinam Aravindam Mahotparam Sahasrapatram Kamalam Shatapatram Kusheshayam Pankeruham Tamarasam Sarasam Sarasiruham Bisaprasunam Rajivam Pushkaram Ambhoruham Ambhoruhanija Pushkaram
अम्भोरुहं Hmm. पुष्करम् अम्भोरुहं Hmm. So how many words you told? How many words? 16 महोदय 16. Samudrah next. समुद्रः अब्धिः समुद्रोऽब्धिः समुद्रः अब्धिः कूपारः अकूपारः पारावारः सरित्पतिः उदन्वानुः उदधिः सिन्धुः सरस्वान् उदन्वान् उदधिः उदन्वान् उदधिः सिन्धुः सरस्वान् सागरः अर्णवः रत्नाकरः जलनिधिः यादः पतिः यादवपतिः अपाम्पतिः so 15 very good. Jalam आपः भूम्निः वारि सलिलं कमलं जलं पयः कीरालम् अमृतं जीवनं भुवनं वनं कबन्धम् उदकं पातः पुष्करं सर्वतोमुखम् अम्भः अर्णः तोयः पानीयः तोयं पानीयं नीरः क्षीराम्बुः नीरं सर्वं तत् नपुंसकलिङ्ग नीरं क्षीरम् अम्बु अम्बु शम्बरं मेघपुष्पं घनरसः त्रिषु तर्हि how many words? 27 मीनः पृथुरोमा मत्स्यः मीनः वैसारिणः अण्डजः विसारः शकुली अस्तु गंगा विष्णुपदी जह्नुतनया सुरनगा भागीरथी त्रिपथगा त्रिस्रोता भीष्मसूरपि त्रिस्रोताः भीष्मसूः. How many? 8 names. 8 names. धन्यवादाः. उत्तमम्. पराङ्कुश अंतलिंग प्रातिपदिक प्रथमा विभक्ति रूपम वारौ अग्रिम पदं वदतु. सो इकारान्तः नपुंसकलिङ्गः. किं किं वक्तव्यम्? अन्त लिंग विभक्ति प्रातिपदिक अनन्तरं प्रथमा विभक्ति वारिणी. अम्बस् इत्यत्र अम्बः अम्बसि अम्बांसि सकारान्त नपुंसकलिङ्गः. उत्तमम्. अम्बः अम्बसि अम्बांसि. नेक्स्ट सरस्वान् नकारान्त नपुंसकलिङ्ग नकारान्त पुल्लिङ्ग नकारान्त पुल्लिङ्ग सरस्वान् सरस्वन्तौ सरस्वन्तः. सरस्वान् इत्युक्ते किं? सरस्वान् इत्युक्ते किं? सरस्वान् इत्युक्ते जलमिल्लपा. तत्र पश्यतु. सागरः. सागरः. सरस्वान् इत्युक्ते सागरः. अस्तु. सरः अग्रिम पदम्. सरः सकारान्त नपुंसकलिङ्गः. सरः सरसे सरांसि. उत्तमम्. तदपि सरसी इत्यपि सरसी इत्यपि सरसी अस्ति किल.
अस्तु उदन्वान् उदन्वान् नकारान्त पुल्लिङ्गशब्दः उदन्वान् उदन्वन्तौ उदन्वन्तः अस्तु सरित् तकारान्तः पुल्लिङ्गः सरित् शब्दः पुल्लिङ्गः वा? सरितौ सरितः नपुंसकलिङ्गः सरित् इत्युक्ते अर्थः कः? सरित् इत्युक्ते अर्थः कः? नदी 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 इत्युक्ते स्त्रीलिङ्गः कथं पुल्लिङ्गः भवितुम् अर्हति? तर्हि कः लिङ्गः? क्षम्यताम् कः लिङ्गः इदानीं? किं लिङ्गं? स्त्रीलिङ्गं तकारान्त स्त्रीलिङ्गम् विपाट् अस्तु अग्रे गच्छतु विपाशा सकारान्त पुल्लिङ्गः विपाट् विपाट् विपाजौ विपाजः शकारान्त शका विपाश विपाट् विपाशौ विपाशः अग्रिम अस्तु दुर्नाम अस्तु जलौकस् नकारान्त जलौकस् इति अस्ति दुर्नाम नपुंसकलिङ्गः नकारान्त नकारान्त नपुंसकलिङ्गं वा? अस्तु पश्यामः जलौकस् कः कथमस्ति? सकारान्त नपुंसकलिङ्गः जलौकस् पुल्लिङ्गशब्दः रूपणे जलौका जलौकसो जलौकसः जलौकाः जलौकसो जलौकसः अस्तु इदानीं पश्यतु तत्र विपाट् विपाशा मध्ये भेदः अस्ति विपाशा स्त्री आकारान्त स्त्रीलिङ्गः विपाशा तत्र विपाशा विपाशे विपाशाः जलौकस् इत्यपि स्त्रीलिङ्गशब्दः न तु पुल्लिङ्गशब्दः कृपया तत् पश्यतु जलौकाः तत्र कुत्र अस्ति जलौकस्य कथं तत्र लिङ्गनिर्णयः कर्तव्यः इत्युक्ते तत्र साहचर्यनियमं दृष्ट्वा अस्माभिः निर्णयः कर्तव्यः रक्तपातु जलौकायां स्त्रियां भूम्नि जलौकसः तत्रैव अस्ति स्त्रियां भूम्नि जलौकसः इति स्त्रीलिङ्गे इति तत्र उक्तं तत्र अस्तु इदानीं एकं विषयं वक्तव्यमासीत् अग्रे गच्छामः सन्धिं विभज्य नामलिखत धन्यवादाः पराङ्कुश महोदय श्रूयते वा अनन्तकृष्ण महोदय सन्धि विषये नमस्काराः स्यात् जीवनं स्यात् जीवनं जस्त्वसन्धि ऊर्मिः वा जस्त्व एंड स्तुत्व जस्त्वश्चुत्व जस्त्व ऊर्मिः प्लस वा ऊर्मिर्वा विसर्ग संधि द्वीपो अस्त्री द्वीपः अस्त्री पररूप संधि पूर्वरूप संधि विसर्ग गुण पूर्वरूप Dvipaha will become Dvipo and after that Dvipo महत्सु उल्लोलः सवर्ण दीर्घ संधि भंगस्तरंगः सत्व संधि
विसर्गः सकार भविष्यति. अस्तु. इदानीं match the following. We will do this paribhasha or this one is remaining. Still there are can we do this main? Match the following. Triveni. Mahodaya, match the following. Who wants to do? Vijaya Hetirajan. Vijaya Bhagini. Vijaya. श्रूयते वा Suyate. नमस्कारः. Can you? अस्तु. त्रिवेणी प्रथमवारम् एतत् कृपया दोषः अस्ति चेत् क्षम्यतां. त्रिवेणी समुद्रः इति मम चिन्तनम्. अनन्तरं गङ्गा नदी, Ganga Nadi. नर्मदा नदः वा Nadaha. नार्त् सैड् अस्ति खलु. Nadaha. अनन्तरं अरबी अरबी किम् अर्थः किम् अत्र? अरबी इत्युक्ते Arabi इत्युक्ते Arabian. सी. एतदपि ओ अरबी द्वीपः नास्ति वा? मानसः सरोवर. स्वामी त्रिपतौ जम्बू इति द्वीपः. जम्बू इति द्वीपः. जम्बू इति गौरीकुण्ठः इत्युक्ते वापि वा? कुण्ठः गौरीकुण्ठः. गौरीकुण्ड. Where is it in Himalayas? मधुरा वृन्दावन मध्ये अस्ति इति मम चिन्तनं. गौरीकुण्ठः इति. गौरीकुण्ड is there in Kailash. ओ अस्तु. संवेदः. एतत् एव मम प्रथमवर्गः अस्ति. किञ्चित् क्लेशः. ओ एवं वा? अस्तु चिन्ता नास्ति. पश्यामः. धन्यवादः. इदानीं त्रिवेणी is a संवेदः. आधारः डैम. नागार्जुन is a dam. ओ अस्तु. नागार्जुन सागर is a dam. तिरुपतौ पुष्करिणी अस्ति यत्र स्नानं कर्तुं शक्यते. पुष्करिणी. अस्तु. So Gaurikundaha is the Srotas. It's a spring which comes and which is there, and Surya Kundaha Vapi. So Srotas and Vapi are Gaurikund and Surya Kund. एतत् तत्र एव अस्ति. परिवर्तनं तत्र नास्ति. अतः क्लेशः. अस्तु जि. समीचीनं. धन्यवादः. सम्यक् चलति. अस्तु जि. धन्यवादः. Idanim we have only one more main. We'll finish this main and we'll go for the Raghava Sundara Ullolaha. இது நெட்ரு பண்ணிருக்கல நீங்க. சரி வேண்டாம், உங்களுக்கு சம வேண்டாம். வேற யாரையாவது கேட்கிறேன். தன்யவாதம். I will ask. Whom shall I ask? Radhika Mata. Radhika Mata. Radhika Mata. Okay, I think she is not available. We'll go Daksha. Daksha will. Daksha has left. Daksha is there. Okay, Daksha, can you define these words? Ullolaha. Mahan, Mahodaya.
महानुर्मि महोर्मिः हाँ ओके आवर्तः अम्भसं महोदय आवर्तः इज अम्भसं भ्रमः द्वीपः अंतर्वारी अंतर्वारी जलोच्छ्वासाः जलोच्छ्वासाः परिवाहः परिवाहः अस्तु आतरः आतरस्तरपण्यं स्यात् तरपण्यं स्यात् तरपण्यं द्रोणी द्रोणी काष्ठाम्बुवाहिनी समुद्रियं अब्धिभवः अब्धिभवः अगाधं अतलस्पर्शे पोताधानं क्षुद्रांड यादांसि जलजन्तवः शृंगी मद्गुरस्य प्रिया ह्रदः अगाध जल कुल्या अल्पाकृत्रिमा सरित स्मॉल channel we call it संभेदः सिंधु संगमः वराटकः बीजकोशः वेरी गुड अतीव उत्तमरीत्या उक्तवती so with this we finish वर्गे दत्तानां यादसां नामानि so all the yadasam the aquatic creatures we can list out the names of the aquatic creatures so with this we have finished the vari varga exercises we have one more exercise to go kala varga which we'll be doing tomorrow and after I think we need 2 days for kala varga so dhanyawadaah स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु वेरी गुड धन्यवादाः सर्वेभ्यः राम राम राम